वायुपुराणम् पूर्वार्धम् दशमोऽध्यायः मन्वन्तरादि वर्णनम् सूत उवाच एवं भूतेषु लोकेषु ब्रह्मणा लोककर्तॄणा यदा तान प्रवर्तन्ते प्रजा केनापि हेतुना तमो मात्रावृतो ब्रह्मा तदा प्रभृति दुःखितः ततः स विदधे बुद्धिम् अर्थनिश्चयगामिनी अथात्मनि समस्राक्षे तमो मात्राम् नियामिकाम् राजसत्त्वं पराजित्य वर्तमानं स धर्मतः तप्यते तेन दुःखेन शोकञ्चक्रे जगत्पतिः तमश्च व्यनो दत्तस्मात् रजस्तमसमावृणोत् सत्तम प्रतिनुत्तं वै मिथुनं स व्यजायत अधर्माचरणाजज्ञे हिंसाशोकादजायत ततस्तस्मिन् समुद्भूते मिथुने चरणात्मनि ततश्च भगवानासीत् प्रेतश्च चैव मशिश्रियत् स्वां तनुं स ततो ब्रह्मा तामपोहदभास्वराम् द्विधा करोत् स तं देहम् अर्धेन पुरुषो भवत् अर्धेन नारी सा तस्य शतरूपा व्यजायत प्राकृतां भूतधात्रीं तां कामान् वै सृष्टवान् विभुः सा दिवं पृथिवीं चैव महिम्ना व्याप्यधिष्ठिता ब्रह्मण सा तनुपूर्वा देवमावृत्य तिष्ठति या त्वर्धा सृजते नारी शतरूपा व्यजायत सा देवी नियोतन्तप्त्वा तप परम दुश्चरम् भर्तारं दीप्त यशसम् पुरुषं प्रत्यपद्यत स वै स्वयं भुवः पूर्वं पुरुषो मनोरुच्यते तस्यैव सप्ततियुगं मन्वन्तरमिहोच्यते लब्धा तु पुरुषपत्नीम् शतरूपामयो निजाम् तया स रमते सार्धम् तस्मात् सारथिरुच्यते प्रथमसम्प्रयोगस्य कल्पादौ समवर्तत विराजमसृजद् ब्रह्मा सो भवत्पुरुषो विराट् सम्राण्मानसरूपातो वैराजस्तो मनुस्मृतः स वैराज प्रजासर्गः सत्सर्गे पुरुषो मनुः वैराजात् पुरुषाद्विराजतरूपा व्यजायत प्रियव्रतोत्थानपादौ पुत्रो पुत्रवताम्बरौ
कन्ये द्वे च महाभागे व्याभ्याम जाता प्रजास्विमाः देवी नामना तथा कोतिः प्रसूतिश्चैव ते शुभे स्वायम्भुव प्रसूतिन्तो दक्षाय व्यसृजत् प्रभुः प्राणो दक्षस्तु विज्ञेयः संकल्पो मनोरुच्यते रोचे प्रजापतेश्चैव आकूतिं प्रत्यपादयत् आकूत्यां हितो न यज्ञे मानसस्य रुचे शुभम् यज्ञश्च दक्षिणा चैव यमको संभभूवतुः यज्ञस्य दक्षिणायां च पुत्रा द्वादश जज्ञिरे यामायते समख्याता देवा स्वायं भुवेन्तरे यमस्य पुत्रा यज्ञस्य तस्मात् यामास्तु ते स्मृताः अजिताश्चैव शुकाश्च गणौ द्वौ ब्रह्मण स्मृतौ यामा पूर्वं परिक्रान्ता यतः संज्ञा दिवौ कसः स्वायम्भुव सुतायन्तु प्रसूत्यां लोकमातरः तस्यां कन्याश्चतुर्विंशत् दक्षस्त्वजनयत् प्रभुः सर्वास्ताश्च महाभागाः सर्वा कमललोचनाः योगपत्न्यश्च ता सर्वाः सर्वास्ता योगमातरः श्रद्धा लक्ष्मी धृतिस्तुष्टिः पुष्टिर्मेधा क्रिया तथा बुद्धिर्लज्जा वपुः शान्तिः सिद्धिः कीर्तिस्त्रयोदशी पत्न्यर्थे प्रतिजग्राह धर्मो दक्षायनी प्रभुः द्वाराण्येतानि चैवास्य विहितानि स्वयम्भुवा ताभ्यशिष्टाय वीयस्य एकादश सुलोचनाः ख्यातिः सत्यत सम्भूतिः स्मृतिप्रीतिक्षमा तथा सन्नतिश्च सन्नतेशवानसूया च ऊर्जा स्वाहा स्वध तथा तास्तत प्रत्यपद्यन्त पुनरन्ये महर्षयः रुद्र भृगर्मरीचिश्च अङ्गिरा पुलः क्रतुः पुलस्योत्तेर्वसिष्ठश्च पितरोऽग्रेस्तथैव च सतें भवाय प्रायच्च ख्यातिञ्च भृगवे तथा मरीचये च सम्भूतिं स्मृतिमाङ्गिरसे ददौ प्रीतिं चैव पुलस्याय क्षमां वै पुलहाय च क्रतवे सन्नतिं नाम अनसूयान्तथात्रये ऊर्जं ददौ वसिष्ठाय स्वाहां वै ह्यग्नये ददौ स्वधां चैव पितृभ्यस्तु तास्वपत्याणि वक्ष्यते एते सर्वे महाभागाः प्रज्ञास्वाणुष्ठिता स्थिताः मन्वन्तरेषु सर्वेषु यावदा भूतसंप्लवम्
श्रद्धा कामं विजज्ञे वै दर्पो लक्ष्मी सुत स्मृतः तृतीयास्तु नियमपुत्रस्तुष्टया संतोष उच्यते पुष्ट्या लाभ सुतश्चापि मेधापुत्र श्रुतस्तथा क्रियायास्तु नय प्रोक्तो दण्डसमय एव च बुद्धेर्बौधसुतश्चापि अप्रमादश्च तावुभौ लज्जाया विनयपुत्रो व्यवसायो वपुः सुतः क्षेमशान्तिस्तुतश्चापि सुखं सिद्धेर्व्यजायत यशकीर्ते सुतश्चापि इत्येते धर्मसो नवः कामस्य हर्षपुत्रो वै देव्यारत्या व्यजायत इत्येष वै सुखोदर्कः सर्गो धर्मस्य कीर्तितः यज्ञे हिंसा त्वधर्माधै निकृतिश्चाण्ड्रुतवुभौ निकृत्याण्ड्रुतयोर्यज्ञे भयं नरक एव च माया च वेदना चापि मिथुनद्वयमेतयोः भयाज्ञेत सा माया मृत्युं भूतापहारिणम् वेदनायास्ततश्चापि दुःखं यज्ञेत रौरवात् मृत्ययोर्व्याधिज्वराशोकाः क्रोधोऽसूया च जज्ञिरे दुःखान्तरा स्मृता हेते सर्वे च धर्मलक्षणाः तेषां भार्यास्ति पुत्रो वा ते सर्वे निधना स्मृताः इत्येष तामसः सर्गो यज्ञे धर्मनियामकः प्रजा सृजेति व्याधिष्ठो ब्रह्मणा नीललोहितः सोऽभिद्याय सतीं भार्यान् निर्ममे ह्यात्मसम्भवाम् नाधिकान्न च हीनां स्तान् मानसानात्मनः समान् सहस्रं हि सहस्राणाम् अस्रजत्कृमिवससा तुल्याच्चैवात्मनः सर्वे रूपतेजो बलश्रुतैः पिङ्गलान् सन्निषङ्गांश्च सकपर्धान् विलोहितान् विवासान् हरिकेशांश्च दृष्टिघ्नांश्च कपालिनः बहुरूपान् विरूपांश्च विश्वरूपांश्च रूपिणः रतिनो वर्मिणश्चैव धर्मिणश्च वरूथिनः सहस्रशतबाहुंश्च दिव्यान् भौमान्तरिक्षगान् तूलशीर्षानष्टदंष्ट्रान् उत्तिजि वांस्त्रिलोचनान् अन्नादान्तिशीताधांशच्च व आज्ञपान् सोमपांस्तता मेदपां स्वातिकायांश्च क्षिते कण्ठोग्रमन्यवः सोपासङ्गतलत्रांश्च धन्विनो ह्युपवर्मिणः
आसीनान् धावतश्चैव जृम्बिनश्चैव धिष्ठितान् अद्यापि नोत जपतो युञ्जतो ध्यायतस्तता जलतो वर्षतश्चैव द्योतमानान् प्रधूपितान् बुद्धान् बुद्धतमांश्चैव ब्रह्मिष्ठान् शुभदर्शनान् नीलग्रीवान् सहस्राक्षान् सर्वाश्चाक्षपाचरान् अदृश्यान् सर्वभूतानामायोगान् मोजसः रोदतो द्रवतश्चैव एवं युक्तान् सहस्रशः अपातयामानसृज रुद्ररूपान् सुरोत्तमान् ब्रह्मा दृष्ट्वा ब्रवीदितान् मात्राक्षीरिदृशि प्रजाः स्रष्टव्यानात्मनस्तुल्याः प्रजा नैवाधिकस्त्वया अन्यासृजत्वं भद्रन्ते स्थितोऽहं त्वं सृज प्रजाः एते वै मया मृष्टा विरूपाणि ललिताः सहस्राणां सहस्रन्तो आत्मनोपमनिश्चिताः एते देवा भविष्यन्ति रुद्राणां महाबलाः पृथिव्यामान्तरिक्षे च रुद्रनाम्ना प्रतिश्रुताः शतरुद्रसमाम्नाता भविष्यन्ति ह यज्ञियाः यज्ञभाजो भविष्यन्ति सर्वे देवयुगैः सह मन्वन्तरेषु ये देवा भविष्यन्ति ह छन्दजाः तैः सार्धमीज्यमानास्ते दास्यन्ति ह युगक्षयात् एवमुक्तस्तदा ब्रह्मा महादेवेन धीमता प्रत्युवाच तदा भीमं हृष्यमान प्रजापतिः एवं भवतु भद्रं ते यत ते व्याहृतं प्रभो ब्रह्मणा समनुज्ञाते तदा सर्वमभूत् किल तत प्रभृति देवेषु न प्रासूयत वै प्रजाः ऊर्ध्वरेता स्थितस्थाणोर्यावधाभूत संप्लवम् यस्माच्चोक्तं स्थितोऽस्मीति ततस्ताणुहृति स्मृतः ज्ञानं वैराग्यमैश्वर्यं तपःसत्यं क्षमाधृतिः सृष्टुत्वमात्मसम्बोधस्त्वधिष्ठातृत्वमेव च सृष्टुत्वमात्मसम्बोधस्त्वधिष्ठातृत्वमेव च अत यानि दशैतानि नित्यं तिष्ठन्ति शङ्करे सर्वान् देवान् ऋषींश्चैव समेतानस्तुरैः सह अत्येति तेजसा देवो महादेवस्ततः स्मृतः अत्येति देवानैश्चर्यात् बलेन च महासुरान् ज्ञानेन च मुनीन् सर्वान् योगाद्भूतानि सर्वशः ऋषय ऊचुः
योगं तपश्च सत्यं च धर्मं चापि महामुने माहेश्वरस्य ज्ञानस्य साधनं च प्रजक्ष्वनः येन येन च धर्मेण गतिं प्राप्स्यन्ते वैद्विजाः तत्सर्वं श्रोतुमिच्छामि योगं माहेश्वरं प्रभो वायुर्वाच पञ्चधर्मा पुराणे तु रुद्रेण समुदाहृताः माहेश्वर्यं यथा प्रोक्तं रुद्रैरक्लिष्टकर्मभिः आदित्यैर्वसुभिः साध्यैरश्विभ्याञ्चैव सर्वशः मरुद्भिर्भृगुभिश्चैव ये चान्ये विभुधालयाः यमशुक्रपुरोगैश्च पितृकालान्तकैस्तथा एतेष्वान्येष च बहुभिस्ते धर्मा पर्युपासिताः एतेष्वान्येष च बहुभिस्ते धर्मा पर्युपासिताः ते वै प्रक्षेण कर्माणः हरदाम्बरनिर्मलाः उपासते मुनिगणाः सन्धायात्मानमात्मनि गुरुप्रिय इति युक्ता गुरूणां वै प्रियेप्सवः विमुच्यमानुषं जन्म विहरन्ति च देववत् महेश्वरेण ये प्रोक्ताः पञ्चधर्मा सनातनाः तान् सर्वान् क्रमयोगेन उच्यमानान्निबोधत प्राणायामस्तथा ध्यानं प्रत्याहारोऽथ धारणा स्मरणं चैव योगेऽस्मिन् पञ्चधर्मा प्रकीर्तिताः तेषां क्रमविशेषेण लक्षणं कारणं तथा प्रवक्ष्यामि तथा तत्त्वं यथा रुद्रेण भाषितम् प्राणायामगतिष्वपि प्राणस्यायाम उच्यते सच्चापि त्रिविध प्रोक्तो मन्दमद्योत्तमस्तता प्राणानां च निरोधस्तु सप्राणायाम संहितः प्राणायाम प्रमाणं तु मात्र वै द्वादश स्मृताः मन्दो द्वादशमात्रस्तु उद्वाता द्वादश स्मृताः मध्यमश्च द्विरुद्वातश्चतुर्विंशति मात्रिकः उत्तमस्तत्रैरुद्वातो मात्रा षट्त्रिंशदुच्यते स्वेदकम्पविषादानां जननो ह्युत्तमस्मृतः इत्येतत्त्रिविधं प्रोक्तं प्राणायामस्य लक्षणं प्रमाणं च समासेन लक्षणं च निबोधत सिंहो वा कुञ्जरो वापि तथान्यो वा मृगो वने गृहीत सेव्यमानस्तु मृदो समुपजायते तथा प्राणो दुराधर्षः सर्वेषामकृतात्मनां योगतस्येव्यमानस्तु
एवाप्यासतो व्रजेत् सच्चैव हि यथा सिंहः कुञ्जरो वापि दुर्बलः कालान्तरवशाद्योगात् गम्यते परिमर्दनात् परिधाय मनोमन्दं वश्यत्वं चाधिगच्छति परिधाय मनोदेवं तथा जीवति मारुतः वश्यत्वं हि यतवायोर्गच्छते योगमस्थितः तदा स्वच्छन्दत प्राणं नयते यत्र चेच्छति यथा सिंहो गजो वापि वश्यत्वाधवतिष्ठते अभयाय मनुष्याणां मृगेभ्यः संप्रवर्तते यथा परिचितश्चायं वायुर्वै विश्वतो मुखः परिध्याय मानः संवृद्धः शरीरे किल्बिषन्दः प्राणायामेन युक्तस्य विप्रस्य नियतात्मनः सर्वे दोषा प्रणश्यन्ते सत्त्वस्तश्चैव जायते तपांसि यानि तप्यन्ते व्रतानि नियमाश्च ये सर्वयज्ञफलं चैव प्राणायामश्च तत्समः अभिन्धुं यः कोशाग्रेण मासि मासि समश्रुते संवत्सरशतं साग्रं प्राणायामञ्च तत्समम् प्राणायामैर्दहैर्दोषान् धारणाभिश्च किल्बिषम् प्रत्याहारेण विषयान् ध्यानेनानाश्वरान् गुणान् तस्माद्युक्तः सदा योगे प्राणायामः परो भवेत् सर्वपापविशुद्धात्मा परं ब्रह्मादि गच्छति इति श्रीमहापुराणे वायुप्रोक्ते मन्वन्तरादिवर्णनं नाम दशमोऽध्यायः।